यस्मिन् विन्यस्य भारं विजयिनि जगतां जङ्गमस्थावराणां लक्ष्मीनारायणाख्यं मिथुनमनुभवत्यद्वारान् विहारान् आरोग्यं भूतिमायुः कृतमिह बहुना यद्यदास्तापदं वः तत्तत्सद्यः समस्तं दिशतु स पुरुषो दिव्यहेत्यश्वत्ति पद्यानां तत्त्वविद्यार्जुमणिगिरीशविद्यङ्गसङ्ख्याधराणाम् अच्छीष्वङ्गेषु नेम्यादिषु चर परमतः पुंसि षड्विंशतेश्च सङ्घैः सौदर्शनमिह पठति कृतमिदं कोरनारायणेन स्तोत्रं निर्विष्टभोगो भजति स परमां चक्रसायुज्यलक्ष्मीं सौदर्शनं स्तोत्रमिह पठति सह चक्रसायुज्यलक्ष्मीं भजति। ओं श्री सुदर्शनाय हेतिराजाय नमः। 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 ओं श्री सुदर्शनाय हेतिराजाय नमः।